गीता अध्याय 1। ओम नमो भगवते वासुदेवाय। अथ प्रथमोऽध्यायः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सव मामका पाण्डवाश्चैव किमकुर्वत सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत् पश्यैतां पाण्डुपुत्राणाम् आचार्या महतीं च व्यूढान् नृपदपुत्रेण तव शिष्येण धीमता अत्र शूरमहेश्वासा भीमार्जुनसमायुधि युधानो विराटश्च द्रुपदश्च महारथः दुष्टकेतुश्चेकितान् काशीराजश्च वीरवान् पुरुजित् कुन्तिभोजश्च शैव्यश्च नरपुङ्गव युधामन्युश्च विक्रान्त उत्तमौजश्च वीरवान् सौभद्रौ द्रौपदेयाश्च सर्व एव महारथा अस्माकं तु विशिष्टा ये तान्निबोध द्विजोत्तम नायका मम सैन्यस्य सञ्जार्थ्यन्तां ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जय अश्वत्थामविकर्णश्च सौमदत्त्यस्तथैव च अन्ये च बहवः शूरा मदर्थे तप्तजीविता नानाशस्त्रप्रहरणा सर्वे युद्धविशारदा अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेदेश बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथाभागं व्यवस्थिता भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं कुरु विद्यं पितामह सिंहनादं विनद्योच्चैः शङ्खं दद्मो प्रतापवन् तथा शङ्खाश्च भैर्यश्च पणवाणकगोमुखा सहसैवाभ्यहन्यन्तः शशब्दस्तु मुलोऽभवत् तदा श्वेतैर्हरैर्युक्ते महत्यस्सन्धने स्थिता माधव पाण्डवश्चैव दिव्यौ शङ्खौ प्रणमतु पाञ्चजन्यो ऋषिकेशो देवदत्तं धनञ्जय पौण्डरदत्तो महाशङ्ख भीमकर्मा मृगोदर अनन्त विजयो राजा कुन्तीपुत्रो युधिष्ठिर नकुल सहदेवश्च सुघोष मणिपुष्पकौ काश्यश्च परमेश्वास श्रीखण्डी च महारथ दुष्टद्युम्न विराटश्च सात्यकिश्च पराजित नृपरौ द्रौपदेयाश्च सर्वश पृथिवीपते सौभद्रश्च महाबाहु शङ्खं दद्मौ पृथक् पृथक् सघोषो धार्तराष्ट्राणां हृदयानि व्यधारयत् नभश्च पृथिवीं चैव तुमुलो व्यावुनादयन् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वज प्रभुत्ते शस्त्रसम्पाते धनुरुद्यं न पाण्डव ऋषिकेशन्तबद्धावाक्यम् इदमाह मणिपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयाम्यच्युत यावदेतान् निरीक्षेह योद्धुकामानवश्रिता कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्समानान् वीक्षेह य एतेत समागता धार्तराष्ट्रस्य दुर्बुद्धे युद्धे प्रियचिकीर्षव। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। श्रीकृष्णार्पणमस्तु। सम्पूर्णम्।